सम्भाषणपरिचयः धावति runs, गच्छति goes, पश्यति sees, पिबति drinks, खादति eats, क्रीडति plays, त्वं you, वयं we, ते they, अहं I, सः he, यूयं you. तव नाम किं? What is your name? मम नाम रामः. My name is Ram. अयं कः? Who is he? अयं मम पिता. He is my father. इयं का? Who is she? इयं मम माता. She is my mother. इदं किं? What is this? इदं फलं. This is a fruit. अहं धावामि. I run. अहं गच्छामि. I go. त्वं गच्छसि. You go. सः गच्छति. He goes. अहं पश्यामि. I see. त्वं सूर्यं पश्यसि. You see the sun. सः सूर्यं पश्यति. He sees the sun. अहं जलं पिबामि. I drink water. त्वं जलं पिबसि. You drink water. सः जलं पिबति. He drinks water. वयं फलं खादामः. They eat fruit. देवा we we जी sorry जी. Correct. We eat fruit. यूयम् अन्नं खादथ. You they all eat food. யூயம் இருக்கிறதுனால you all they all அஜி. Okay जी. You all okay जी. You all eat fruit. ते अन्नं खादन्ति. They all eat fruit. Correct अजि. Correct. वयं दीपं पश्यामः. We see the lamp. यूयं दीपं पश्यत. You all see the lamp. ते दीपं पश्यन्ति. They all see the lamp. वयं क्रीडामः. We all play. यूयं क्रीडत. You all play. ते क्रीडन्ति. They all play. वयं पाठं लिखामः. We all write the lesson. यूयं पाठं लिखत. You all write the lesson. ते पाठं लिखन्ति. They all write the lesson. अभ्यास. अयं कः? अयं मम पिता. इयं का? इयं मम माता. त्वं किं पश्यसि? मम सूर्यं अहं सूर्यं पश्यामि. सः किं पिबति? सः जलं पिबति. अहं धावामि. त्वं सूर्यं पश्यसि. सः जलं पिबति. सः क्रीडति. Very good. मम तव. Mine yours. अत्र तत्र. Here there. गच्छ आगच्छ. Go come. Very good. धाव to run. एकवचनं द्विवचनं बहुवचनं. प्रथमपुरुषः धावति धावतः धावन्ति. मध्यमपुरुषः धावसि धावतः धावथ. उत्तमपुरुषः धावामि धावावः धावामः. Very good. Nanna சொன்னீங்கம்மா. First class. Very good. Thank you.